प्रियदर्शकाः नमस्कारः। अद्य वयं स्मः चेन्नैनगरे, यत्र संस्कृतलघुचलच्चित्रमहोत्सवस्य आयोजनम् अपि जातं। वस्तुतः अहम् अद्य पार्श्वे अस्मि महोदयस्य श्रीरीशुकुमारस्य, यः संस्कृतभारत्याम् अखिलभारतीय स्तरे कार्यं करोति, प्रचारप्रमुखः वर्तते असौ। तर्हि महोदय, वार्तावल्यां भवतः तु आदौ स्वागतमस्ति। मम प्रथमः प्रश्नः एषः यत् अखिलभारतीयस्तरे भवान् संस्कृतस्य नाम प्रचारप्रसारः इतोपि नाम द्विगुणितः अधिकः स्यात् एवं तत्र ध्यात्वा भवान् सर्वं कार्यं करोति, वस्तुतः सर्वं सम्पादयन् अस्ति। तर्हि अत्र किं परिवर्तनं जायमानमस्ति विगतेषु 40 वर्षेषु भवद्दृष्ट्यां? पूर्वं सामान्यव्यवहारे संस्कृतं न दृश्यते स्म। अधुना सामान्यव्यवहारे जनाः संस्कृतेन भाषन्ते, सम्भाषणं कुर्वन्ति। कदाचित् केचन जनाः संस्कृतमातृभाषिणः अपि सन्ति। येषां गृहे सर्वे संस्कृतेन एव भाषन्ते, तादृशानि गृहाणि अपि सन्ति। अतः संस्कृतं श्रोतुं श्रोतारः प्रेक्षकाः लब्धाः सन्ति। एवम् एतदेकं परिवर्तनम् अधुना दृश्यते। संस्कृतं श्रोतुं, संस्कृतव्याख्यानं श्रोतुं, संस्कृतचलच्चित्राणि द्रष्टुं जनाः आगच्छन्ति। एषः एकः उत्तमः परिवर्तनविषयः अस्ति। अस्तु, यथा भवता उक्तं चलच्चित्राणाम् अपि सन्दर्भः भवता स्मृतः, तर्हि नाम अचिरादेव तत्र पञ्चमः तत् संस्कृतलघुचलच्चित्रमहोत्सवः आयोजितं गतः अस्ति। तर्हि अत्र नाम कति चलच्चित्राणि आगतानि यदाधृत्य नाम संस्कृतज्ञाः अपि आत्मगौरवम् अनुभवेयुः, यत् वस्तुतः संस्कृते नाममात्रं नाम चलच्चित्रं न भवति, वस्तुतः बहूनि चलच्चित्राणि ईदृशेषु अवसरेषु निर्मीयमाणानि सन्ति इति। सत्यं, 5-6 वर्षात् प्राक् यदि भवता अनुभूतं स्यात् तर्हि एतादृशानि चलच्चित्राणि, लघुचलच्चित्राणि न दृश्यन्ते स्म। सत्यं, परन्तु यूनां सहभागः अधुना सर्वेषां हस्ते ब्रह्मणभाषायन्त्रमस्ति। तत्र नाम के विषयाः भवता दृष्टिं गताः, यत् केवलं धर्मः आसीत् वा, भक्तिः आसीत् वा, राजनीतिः? वयं तु एवं सूचितवन्तः यत् ये वर्तमानकालीनाः विषयाः भवन्तु। एवं संस्कृतम् इत्युक्ते पुरातनं प्राचीनं तावदेव न, संस्कृतं वर्तमानकाले अपि अस्ति, सामान्यजनानां व्यवहारेषु अस्ति। अधुना यदि वयं पश्यामः यूनां समस्याः, तं विषयम् अधिकृत्य चलच्चित्राणि, महाविद्यालयीन छात्राणां प्रश्नाः, तेषाम् अनुभवाः, तान् अधिकृत्य चलच्चित्राणि, एतादृशानि बहूनि चलच्चित्राणि अधुना आगच्छन्तः सन्ति। वयं तथैव सूचितवन्तः यत् विषयाः वर्तमानकालीनः भवेत्। अतः विविधेषु विषयेषु संस्कृतेन युवकाः चलच्चित्राणि कुर्वन्ति। तस्य शनैः अहं मन्ये एषः यदि प्रसारः इतोपि वर्धते तर्हि संस्कृतं प्रत्येकं जनस्य हस्ते वयं नयामः। प्रसारस्य क्षेत्रं वस्तुतः इदानीं यद् वर्तते नाम सुविस्तृततरं तदस्ति नाम अन्तर्जालीयक्षेत्रं। तर्हि यत्र नाम फेस्बुक् अस्ति, सोशल् मीडिया, सोशल् मीडिया इति सामान्यतः एकशब्देन यदि वदामः, तर्हि सोशल् मीडिया इत्यत्र संस्कृतज्ञाः येऽपि कार्यं कुर्वन्तः सन्ति, तान् भवान् कथमिव तत्र विकासयति? वयं संस्कृतभारती द्वारा एतेषु सर्वेषु सामान्यतः मुख्य ये प्लेट्फार्म्स् सन्ति सोशल् मीडिया मध्ये, उदाहरणार्थं ट्विटर्, अधुना एक्स् इति अस्ति, अथवा फेस्बुक्, इन्स्टाग्राम्, कू अस्ति, थ्रेड्स् इति अस्ति, अथवा एतेषु सर्वेषु, तथैव टेलिग्राम् मध्ये चानल्, वाट्सप् चानल्, एवं वयं संस्कृतभारती नाम्ना सर्वत्र सर्वेषु प्लेट्फार्म् मध्ये अस्माभिः निर्मितानि सन्ति। तत्र युवकाः भिन्नभिन्नविषयेषु पोस्ट् लिखन्ति, चित्राणि निर्मान्ति, ग्राफिक्स् कुर्वन्ति, तेन आधारेण वयं प्रसारयामः, ते प्रेषयन्ति युवकाः। तत्र मुख्यतः संस्कृतविषये अस्माकम् एवं दृष्टिः अस्ति यत् संस्कृतविषये जनानां मनसि ये भ्रमाः सन्ति तेषां निराकरणं भवेत्। उदाहरणार्थं संस्कृतं कठिनम् इति जनाः चिन्तयन्ति, वयं सरलमानकसंस्कृतस्य उपयोगं कुर्मः।
तेन कारणेन सरलतया जनाः अवगच्छन्ति। यदि वयं सरलतया संस्कृतेन वदामः जनाः अवगच्छन्ति। सत्यम्। अतः संस्कृतं सरलं। द्वितीयं संस्कृतं केवलं धर्मविषये वा दर्शनविषये तत्त्वज्ञानविषये केवलं व्याकरणम् एवं संस्कृते नास्ति। तर्हि संस्कृते सर्वे विषयाः भवितुमर्हन्ति, वर्तमानकालीनाः विषयाः भवितुमर्हन्ति। एतद्वयं दर्शयामः। द्वितीयं यथा संस्कृतविषये भ्रमाः सन्ति तेषां निराकरणं, तथैव संस्कृतस्य ज्ञानवैभवं। संस्कृतं ज्ञानभाषा वर्तते। अतः तस्याः यद् ज्ञानवैभवमस्ति तदपि जनानां पुरतः आगच्छति। वयं सैन्स् इन् संस्कृत इति विषयम् अधिकृत्य वर्षद्वयं वयं प्रति सप्ताहम् एकं पोस्ट् वयं कृतवन्तः। कौटिल्य अर्थशास्त्रम् इति विषयं स्वीकृत्य वयम् एकवर्षपर्यन्तं प्रतिसप्ताहं पोस्ट् कृतवन्तः। शोधात्मकं भरतमुनिनाट्यशास्त्रविषये। तर्हि एवं जनाः जानीयुः यत् एतादृशाः ग्रन्थाः संस्कृते सन्ति। एतेषाम् अध्ययनं वर्तमानकाले अपि उपयुक्तम्। एतत् जनाः अनुभवेयुः। जी महोदयः, वस्तुतः वयमपि प्रचारकर्मणि निरताः यथा भवन्तः नाम तत्र वीक्षन्ते एव। तर्हि अहं ज्ञातुकामः यत् दूरदर्शनादिषु ये कार्यक्रमाः भवन्ति ते कथमिव भवद्दृष्ट्यां कथमिव तत्र संस्कृतस्य प्रचारकर्मणि स्वयोगदानं नाम तत्र अग्रे कुर्वन्ति, योगदानं प्रयच्छन्ति। अहं मन्ये अस्माभिः बिन्दुद्वयं स्वीकृत्य एकं संस्कृतविषये भ्रमाणां निराकरणं, तथैव संस्कृतस्य ज्ञानवैभवं जनानां पुरतः उपस्थापनीयं। भारतीयज्ञानविज्ञानपरम्परा सर्वं संस्कृते एव अस्ति सामान्यतः। अतः भारतीयज्ञानविज्ञानपरम्परायाः अवगमनं सामान्यजनानां नास्ति। नैकेषु विषयेषु लक्षशः शतशः ग्रन्थाः सन्ति इति जनाः न जानन्ति। अतः तद् ज्ञानं जनानां भवेत्। एतदर्थं दूरदर्शनमाध्यमेन अपि इलेक्ट्रानिक् मीडिया मध्ये अपि एवं यदि भवति तर्हि महते लाभाय। संस्कृतं मनोरञ्जनस्यापि भाषा अस्ति। नाटकानि उत्तमानि नाटकानि संस्कृतेन लिखितानि सन्ति खलु। किमर्थं लिखितानि? जनाः पश्यन्ति स्म, अतः एव ते लिखितवन्तः। अतः संस्कृतं पुरा मनोरञ्जनस्य भाषा आसीदेव। अतः वर्तमानकाले किमर्थं न भवितुमर्हति? यतः जनानां मनोरञ्जनस्य भाषा संस्कृतं भवेत्, तदर्थं तादृशानि चलच्चित्राणि, तादृशानि नाटकानि यदि वयं इलेक्ट्रानिक् माध्यमद्वारा सर्वत्र प्रसारयामः तर्हि सामान्यजनानाम् आकर्षणं भवेत्। मम अन्तिमः प्रश्नः यत् नाम यूनां कृते भवतः कः सन्देशः स्यात् संस्कृतस्य श्रीवृद्ध्यै? अहं तु मन्ये यूनां पुरतः एतदेकम् आह्वानमस्ति यत् अस्माकं पूर्वजानाम् एतद् ज्ञानभण्डारं वयम् उद्घाटयामः, तद् जनानां पुरतः आनयामः। अनेन ज्ञानेन एव अस्माकं पूर्वजाः भारतं सुवर्णशालिनं राष्ट्रं कृतवन्तः, वैभवशालिनं राष्ट्रं कृतवन्तः। तद् ज्ञानम् अस्माभिः किमर्थं त्यक्तव्यं? तद् ज्ञानम् अस्माभिः स्वीकरणीयं। हाँ, अन्यभाषाभिः यद् ज्ञानम् अस्ति तदपि स्वीकुर्मः, परन्तु संस्कृते यद् ज्ञानम् अस्ति तद् ज्ञानभण्डारमपि वयं स्वीकृत्य अन्यभाषासु अपि अस्ति तदपि स्वीकुर्मः। द्वयोः संयोजनेन वर्तमानसमस्यानां निराकरणं कृत्वा भारतं पुनः विश्वे सर्वश्रेष्ठं राष्ट्रं, वैभवशालिनं राष्ट्रं कुर्मः। एतादृशम् आह्वानम् अधुना युवभिः स्वीकरणीयम् इति अहं मन्ये। जी सत्यं। दर्शकाः, एष महोदयः आसीत् श्रीरिषुकुमारः, यः नाम संस्कृतस्य प्रचारकर्मणि नाम किं किं संस्कृतभारती आचरति अथ अस्माभिः किं किं कर्तव्यम् एतत् सर्वं तावत् विशदितवान्। तावत् महोदय भवता अत्र नाम अस्मभ्यं समयः उपकल्पितः, तदर्थं बहुशः धन्यवादाः नमामि। अहमपि पुनरपि धन्यवादाः।